अथ सप्तश्लोकी दुर्गा अथ सप्तश्लोकी दुर्गा अथ सप्तश्लोकी दुर्गा शिव उवाच शिव उवाच शिव उवाच देवि त्वं भक्तसुलभे देवि त्वं भक्तसुलभे देवि त्वं भक्तसुलभे सर्वकार्यविधायिने सर्वकार्यविधायिनी सर्वकार्यविधायिनी कलौ हि कार्यसिद्ध्यर्थम् कलौ हि कार्यसिद्ध्यर्थं कलौ हि कार्यसिद्ध्यर्थम् उपायं ब्रूहि यत्नतः उपायं ब्रूहि यत्नतः उपायं ब्रूहि यत्नतः कलौ हि कार्यसिद्ध्यर्थमुपायं ब्रूहि यत्नतः कलौ हि कार्यसिद्ध्यर्थमुपायं ब्रूहि यत्नतः कलौ हि कार्यसिद्ध्यर्थमुपायं ब्रूहि यत्नतः देवि त्वं भक्तसुलभे सर्वकार्यविधायिने कलौ हि कार्यसिद्ध्यर्थमुपायं ब्रूहि यत्नतः देवि त्वं भक्तसुलभे सर्वकार्यविधायिनी कलौ हि कार्यसिद्ध्यर्थमुपायं ब्रूहि यत्नतः देवि त्वं भक्तसुलभे सर्वकार्यविधायिनी कलौ हि कार्यसिद्ध्यर्थमुपायं ब्रूहि यत्नतः देव्युवाच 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 शृणु देव प्रवक्ष्यामि शृणुदेव प्रवक्ष्यामि शृणुदेव प्रवक्ष्यामि कलौ सर्वेष्टसाधनम् कलौ सर्वेष्टसाधनम् कलौ सर्वेष्टसाधनम् शृणु देव प्रवक्ष्यामि कलौ सर्वेष्टसाधनम् शृणुदेव प्रवक्ष्यामि कलौ सर्वेष्टसाधनम् शृणुदेव प्रवक्ष्यामि कलौ सर्वेष्टसाधनम् मया तवैव स्नेहेन मया तवैव स्नेहेन मया तवैव स्नेहेन प्यम्बास्तुतिः प्रकाश्यते प्यम्बास्तुतिः प्रकाश्यते प्यम्बास्तुतिः प्रकाश्यते मया तवैव स्नेहेनाप्यम्बास्तुतिः प्रकाश्यते मया तवैव स्नेहेन प्यम्बास्तुतिः प्रकाश्यते मया तवैव स्नेहेन प्यम्बास्तुतिः प्रकाश्यते शृणु देव प्रवक्ष्यामि कलौ सर्वेष्टसाधनम् मया तवैव स्नेहेनाप्यम्बास्तुतिः प्रकाश्यते शृणुदेव प्रवक्ष्यामि कलौ सर्वेष्टसाधनम् मया तवैव स्नेहेनाप्यम्बास्तुतिः प्रकाश्यते शृणुदेव प्रवक्ष्यामि कलौ सर्वेष्टसाधनम् मया तवैव स्नेहेनाप्यम्बास्तुतिः प्रकाश्यते शृणु देव प्रवक्ष्यामि कलौ सर्वेष्टसाधनम् मया तवैव स्नेहेनाप्यम्बास्तुतिः प्रकाश्यते शृणुदेव प्रवक्ष्यामि कलौ सर्वेष्टसाधनम् मया तवैव स्नेहेनाप्यम्बास्तुतिः प्रकाश्यते शृणुदेव प्रवक्ष्यामि कलौ सर्वेष्टसाधनम् मया तवैव स्नेहेनाप्यम्बास्तुतिः प्रकाश्यते ॐ शिव उवाच देवि त्वं भक्तसुलभे सर्वकार्यविधायिने कलौ हि कार्यसिद्ध्यर्थमुपायं ब्रूहि यत्नतः देव्युवाच शृणु देव प्रवक्ष्यामि कलौ सर्वेष्टसाधनम् मया तवैव स्नेहेनाप्यम्बास्तुतिः प्रकाश्यते शिव उवाच देवि त्वं भक्तसुलभे सर्वकार्यविधायिनी कलौ हि कार्यसिद्ध्यर्थमुपायं ब्रूहि यत्नतः देव्युवाच शृणुदेव प्रवक्ष्यामि कलौ सर्वेष्टसाधनम् मया तवैव स्नेहेनाप्यम्बास्तुतिः प्रकाश्यते शिव उवाच देवि त्वं भक्तसुलभे सर्वकार्यविधायिनी कलौ हि कार्यसिद्ध्यर्थमुपायं ब्रूहि यत्नतः देव्युवाच शृणुदेव प्रवक्ष्यामि कलौ सर्वेष्टसाधनम् मया तवैव स्नेहेनाप्यम्बास्तुतिः प्रकाश्यते ओम श्री दुर्गा सप्तश्लोकी स्तोत्रमन्त्रस्य
ॐ अस्य श्री दुर्गा सप्तश्लोकी स्तोत्रमन्त्रस्य ॐ अस्य श्री दुर्गा सप्तश्लोकी स्तोत्रमन्त्रस्य नारायण ऋषिः नारायण ऋषिः नारायण ऋषिः अनुष्टुप् छन्दः अनुष्टुप् छन्दः अनुष्टुप् छन्दः श्री महाकाली महालक्ष्मी महासरस्वत्यो देवताः श्री महाकाली महालक्ष्मी महासरस्वत्यो देवताः श्री महाकाली महालक्ष्मी महासरस्वत्यो देवताः श्री दुर्गा प्रीत्यर्थम् श्री दुर्गा प्रीत्यर्थम श्री दुर्गा प्रीत्यर्थम सप्तश्लोकी दुर्गा पाठे विनियोगः सप्तश्लोकी दुर्गा पाठे विनियोगः सप्तश्लोकी दुर्गा पाठे विनियोगः ओम श्री दुर्गा सप्तश्लोकी स्तोत्रमन्त्रस्य नारायण ऋषिः अनुष्टुप् छन्दः श्री महाकाली महालक्ष्मी महासरस्वत्यो देवताः श्री दुर्गा प्रीत्यर्थं सप्तश्लोकी दुर्गा पाठे विनियोगः ओम अस्य श्री दुर्गा सप्तश्लोकी स्तोत्रमन्त्रस्य नारायण ऋषिः अनुष्ठुप् छन्दः श्री महाकाली महालक्ष्मी महासरस्वत्यो देवताः श्री दुर्गा प्रीत्यर्थं सप्तश्लोकी दुर्गा पाठे विनियोगः ओम अस्य श्री दुर्गा सप्तश्लोकी स्तोत्रमन्त्रस्य नारायण ऋषिः अनुष्ठुप् छन्दः श्री महाकाली महालक्ष्मी महासरस्वत्यो देवताः श्री दुर्गा प्रीत्यर्थं सप्तश्लोकी दुर्गा पाठे विनियोगः ओन्नानि नामपि चेतांसि ॐ ज्ञानिनामपि चेतांसि ॐ ज्ञानिनामपि चेतांसि देवी भगवती हि सा देवी भगवती हि सा देवी भगवती हि सा ज्ञानि नामपि चेतांसि देवी भगवती हि सा ॐ ज्ञानिनामपि चेतांसि देवी भगवती हि सा ॐ ज्ञानिनामपि चेतांसि देवी भगवती हि सा बलादाकृष्य मोहाय बलादाकृष्य मोहाय बलादाकृष्य मोहाय महामाया प्रयच्छते महामाया प्रयच्छति महामाया प्रयच्छति बलादाकृष्य मोहाय महामाया प्रयच्छते बलादाकृष्य मोहाय महामाया प्रयच्छति बलादाकृष्य मोहाय महामाया प्रयच्छति ज्ञानि नामपि चेतांसि देवी भगवती हि सा बलादाकृष्य मोहाय महामाया प्रयच्छते ॐ ज्ञानिनामपि चेतांसि देवी भगवती हि सा बलादाकृष्य मोहाय महामाया प्रयच्छति ॐ ज्ञानिनामपि चेतांसि देवी भगवती हि सा बलादाकृष्य मोहाय महामाया प्रयच्छति ज्ञानि नामपि चेतांसि देवी भगवती हि सा बलादाकृष्य मोहाय महामाया प्रयच्छति ॐ ज्ञानिनामपि चेतांसि देवी भगवती हि सा बलादाकृष्य मोहाय महामाया प्रयच्छति ॐ ज्ञानिनामपि चेतांसि देवी भगवती हि सा बलादाकृष्य मोहाय महामाया प्रयच्छति दुर्गे स्मृता हरसि भीतिमशेषयन्तोः दुर्गे स्मृता हरसि भीतिमशेषजन्तोः दुर्गे स्मृता हरसि भीतिमशेषजन्तोः स्वस्थैः स्मृता मतिमतीव शुभान् ददासि स्वस्थैः स्मृता मतिमतीव शुभान् ददासि स्वस्थैः स्मृता मतिमतीव शुभान् ददासि दुर्गे स्मृता हरसि भीतिमशेषयन्तोः स्वस्थैः स्मृता मतिमतीव शुभान् ददासि दुर्गे स्मृता हरसि भीतिमशेषजन्तोः स्वस्थैः स्मृता मतिमतीव शुभान् ददासि दुर्गे स्मृता हरसि भीतिमशेषजन्तोः स्वस्थैः स्मृता मतिमतीव शुभान् ददासि
దారిద్ర్య దుఃఖ భయహారిణి కాత్వదన్యా దారిద్ర్య దుఃఖ భయహారిణి కాత్వదన్యా దారిద్ర్య దుఃఖ భయహారిణి కాత్వదన్యా సర్వోపకారకరణాయ సదార్ద్రచిత్తా సర్వోపకారకరణాయ సదార్ద్రచిత్త సర్వోపకారకరణాయ సదార్ద్రచిత్త దారిద్ర్య దుఃఖ భయహారిణి కాత్వదన్యా సర్వోపకారకరణాయ సదార్ద్రచిత్తా దారిద్ర్య దుఃఖ భయహారిణి కాత్వదన్యా సర్వోపకారకరణాయ సదార్ద్రచిత్త దుర్గే స్మృతా హరసి భీతిమశేష జంతో స్వస్థే స్మృతా మతిమతీవ శుభాన్ దదాసి దారిద్ర్య దుఃఖ భయహారిణి కాత్వదన్యా సర్వోపకారకరణాయ సదార్ద్రచిత్తా దుర్గే స్మృతా హరసి భీతిమశేష జంతోః స్వస్థై స్మృతా మతిమతీవ శుభాన్ దదాసి దారిద్ర్య దుఃఖ భయహారిణి కాత్వదన్యా సర్వోపకారకరణాయ సదార్ద్రచిత్త దుర్గే దుర్గే స్మృతా హరసి భీతిమశేష జంతో స్వస్థై స్మృతా మతిమతీవ శుభాన్ దదాసి దారిద్ర్య దుఃఖ భయహారిణి కాత్వదన్యా సర్వోపకారకరణాయ సదార్ద్రచిత్తా దుర్గే సర్వమంగళ మాంగళ్యే సర్వమంగళమాంగళ్యే సర్వమంగళమాంగళ్యే శివే సర్వార్థ సాధికే శివే సర్వార్థసాధికే శివే సర్వార్థసాధికే సర్వమంగళ మాంగళ్యే శివే సర్వార్థ సాధికే సర్వమంగళమాంగళ్యే శివే సర్వార్థసాధికే సర్వమంగళమాంగళ్యే శివే సర్వార్థసాధికే శరణ్యే త్ర్యంబకే గౌరీ శరణ్యే త్ర్యంబకే గౌరీ శరణ్యే త్ర్యంబకే గౌరీ నారాయణి నమోస్తుతే నారాయణి నమోస్తుతే నారాయణి నమోస్తుతే శరణ్యే త్ర్యంబకే గౌరీ నారాయణి నమోస్తుతే శరణ్యే త్ర్యంబకే గౌరి నారాయణి నమోస్తుతే శరణ్యే త్ర్యంబకే గౌరి నారాయణి నమోస్తుతే సర్వమంగళ మాంగళ్యే శివే సర్వార్థ సాధికే శరణ్యే త్ర్యంబకే గౌరీ నారాయణి నమోస్తుతే సర్వమంగళమాంగళ్యే శివే సర్వార్థసాధికే శరణ్యే త్ర్యంబకే గౌరి నారాయణి నమోస్తుతే సర్వమంగళమాంగళ్యే శివే సర్వార్థసాధికే శరణ్యే త్ర్యంబకే గౌరి నారాయణి నమోస్తుతే సర్వమంగళ మాంగళ్యే శివే సర్వార్థ సాధికే శరణ్యే త్ర్యంబకే గౌరీ నారాయణి నమోస్తుతే శరణాగత దీనార్త శరణాగత దీనార్త శరణాగత దీనార్త పరిత్రాణపరాయణే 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 శరణాగత దీనార్త పరిత్రాణపరాయణే శరణాగత దీనార్త పరిత్రాణపరాయణే శరణాగత దీనార్త పరిత్రాణపరాయణే సర్వస్యార్తి హరే దేవి సర్వస్యార్తి హరే దేవి సర్వస్యార్తి హరే దేవి నారాయణి నమోస్తుతే నారాయణి నమోస్తుతే నారాయణి నమోస్తుతే సర్వస్యార్తి హరే దేవి నారాయణి నమోస్తుతే సర్వస్యార్తి హరే దేవి నారాయణి నమోస్తుతే సర్వస్యార్తి హరే దేవి నారాయణి నమోస్తుతే శరణాగత దీనార్త పరిత్రాణపరాయణే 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 సర్వస్యార్తి హరే దేవి నారాయణి నమోస్తుతే
सर्वस्वरूपे सर्वेशे सर्वस्वरूपे सर्वेशे सर्वस्वरूपे सर्वेशे सर्वशक्ति समन्विते सर्वशक्ति समन्विते सर्वशक्ति समन्विते सर्वस्वरूपे सर्वेशे सर्वशक्ति समन्विते सर्वस्वरूपे सर्वेशे सर्वशक्ति समन्विते सर्वस्वरूपे सर्वेशे सर्वशक्ति समन्विते भयेभ्यस्त्राहि नो देवी भयेभ्यस्त्राहि नो देवी भयेभ्यस्त्राहि नो देवी दुर्गे देवी नमोऽस्तुते दुर्गे देवी नमोऽस्तुते दुर्गे देवी नमोऽस्तुते भयेभ्यस्त्राहि नो देवी दुर्गे देवी नमोऽस्तुते भयेभ्यस्त्राहि नो देवी दुर्गे देवी नमोऽस्तुते भयेभ्यस्त्राहि नो देवी दुर्गे देवी नमोऽस्तुते सर्वस्वरूपे सर्वेशे सर्वशक्ति समन्विते भयेभ्यस्त्राहि नो देवी दुर्गे देवी नमोऽस्तुते सर्वस्वरूपे सर्वेशे सर्वशक्ति समन्विते भयेभ्यस्त्राहि नो देवी दुर्गे देवी नमोऽस्तुते सर्वस्वरूपे सर्वेशे सर्वशक्ति समन्विते भयेभ्यस्त्राहि नो देवी दुर्गे देवी नमोऽस्तुते सर्वस्वरूपे सर्वेशे सर्वशक्ति समन्विते भयेभ्यस्त्राहि नो देवी दुर्गे देवी नमोऽस्तुते सर्वस्वरूपे सर्वेशे सर्वशक्ति समन्विते भयेभ्यस्त्राहि नो देवी दुर्गे देवी नमोऽस्तुते सर्वस्वरूपे सर्वेशे सर्वशक्ति समन्विते भयेभ्यस्त्राहि नो देवी दुर्गे देवी नमोऽस्तुते सर्वस्वरूपे सर्वेशे सर्वशक्ति समन्विते भयेभ्यस्त्राहि नो देवी दुर्गे देवी नमोऽस्तुते रोगानशेषानपहंसि तुष्टा रोगानशेषानपहंसि तुष्ट रोगानशेषानपहंसि तुष्ट दुष्टातु कामान् सकलानभीष्टान् रुष्टातु कामान् सकलानभीष्टान् रुष्टातु कामान् सकलानभीष्टान् रोगानशेषानपहंसि तुष्टा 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 रुष्टातु कामान् सकलानभीष्टान् त्वामाश्रितानान्न विपन्नराणाम् त्वामाश्रितानान्न विपन्नराणाम् त्वामाश्रिता ह्याश्रयतां प्रयान्ति त्वामाश्रिता ह्याश्रयतां प्रयान्ति त्वामाश्रिता ह्याश्रयतां प्रयान्ति त्वामाश्रितानान्न विपन्नराणां त्वामाश्रिता ह्याश्रयतां प्रयान्ति त्वामाश्रितानान्न विपन्नराणां त्वामाश्रिता ह्याश्रयतां प्रयान्ति त्वामाश्रितानान्न विपन्नराणां त्वामाश्रिता ह्याश्रयतां प्रयान्ति रोगानशेषानपहंसि तुष्टा रुष्टातु कामान् सकलानभीष्टान् त्वामाश्रितानान्न विपन्नराणां त्वामाश्रिता ह्याश्रयतां प्रयान्ति रोगानशेषानपहंसि तुष्टा रुष्टातु कामान् सकलानभीष्टान् त्वामाश्रितानान्न विपन्नराणां त्वामाश्रिता ह्याश्रयतां प्रयान्ति रोगानशेषानपहंसि तुष्टा रुष्टातु कामान् सकलानभीष्टान् त्वामाश्रितानान्न विपन्नराणां त्वामाश्रिता ह्याश्रयतां प्रयान्ति रोगानशेषानपहंसि तुष्टा रुष्टातु कामान् सकलानभीष्टान् त्वामाश्रितानान्न विपन्नराणां त्वामाश्रिता ह्याश्रयतां प्रयान्ति सर्वबाधा प्रशमनम्
सर्वबाधाप्रशमनं सर्वबाधाप्रशमनं त्रैलोक्यस्याखिलेश्वरी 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 सर्वाबाधाप्रशमनं त्रैलोक्यस्याखिलेश्वरी सर्वबाधाप्रशमनं त्रैलोक्यस्याखिलेश्वरी सर्वबाधाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव त्वया कार्यम् एवमेव त्वया कार्यम् एवमेव त्वया कार्यम् अस्मद्वैरिविनाशनम् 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 एवमेव त्वया कार्यमस्मद्वैरिविनाशनम् एवमेव त्वया कार्यमस्मद्वैरिविनाशनम् एवमेव त्वया कार्यमस्मद्वैरिविनाशनम् सर्वाबाधाप्रशमनं त्रैलोक्यस्याखिलेश्वरे एवमेव त्वया कार्यमस्मद्वैरिविनाशनम् सर्वबाधाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव त्वया कार्यमस्मद्वैरिविनाशनम् सर्वबाधाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव त्वया कार्यमस्मद्वैरिविनाशनम् ॐ अथ सप्तश्लोकी दुर्गा शिव उवाच देवि त्वं भक्तसुलभे सर्वकार्यविधायिने कलौ हि कार्यसिद्ध्यर्थमुपायं ब्रूहि यत्नतः देव्युवाच शृणु देव प्रवक्ष्यामि कलौ सर्वेष्टसाधनं मया तवैव स्नेहेनाप्यम्बास्तुतिः प्रकाश्यते ओम अस्य श्री दुर्गा सप्तश्लोकी स्तोत्रमन्तस्य नारायण ऋषिः अनुष्टुप् छन्दः श्री महाकाली महालक्ष्मी महासरस्वत्यो देवताः श्री दुर्गा प्रीत्यर्थं सप्तश्लोकी दुर्गा पाठे विनियोगः ॐ ज्ञानिनामपि चेतांसि देवी भगवती हि सा बलादाकृष्य मोहाय महामाया प्रयच्छते दुर्गे स्मृता हरसि भीतिमशेष जन्तोः स्वस्थे स्मृता मतिमतीव शुभान् ददासि दारिद्र्य दुःख भयहारिणिका त्वदन्या सर्वोपकारकरणाय सदार्द्रचित्ता सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यंबके गौरी नारायणि नमोऽस्तुते शरणागत दीनार्थ परित्राणपरायणे सर्वस्यार्तिहरे देवी नारायणि नमोऽस्तुते सर्वस्वरूपे सर्वेशे सर्वशक्तिसमन्विते भयेभ्यस्त्राहि नो देवी दुर्गे देवी नमोऽस्तुते रोगानशेषानपहंसि तुष्टारुष्टादु कामान् सकलानभीष्टान् त्वामाश्रितानान्न विपन्नराणां त्वामाश्रिताह्याश्रयतां प्रयान्ते सर्वाबाधा प्रशमनं त्रैलोक्यस्याखिलेश्वरे एवमेव त्वया कार्यमस्मद्वैरिविनाशनम् ॐ अथ सप्तश्लोकी दुर्गा शिव उवाच देवि त्वं भक्तसुलभे सर्वकार्यविधायिनी कलौ हि कार्यसिद्ध्यर्थमुपायं ब्रूहि यत्नतः देव्युवाच शृणुदेव प्रवक्ष्यामि कलौ सर्वेष्टसाधनं मया तवैव स्नेहेनाप्यम्बास्तुतिः प्रकाश्यते ॐ अस्य श्रीदुर्गा सप्तश्लोकी स्तोत्रमन्त्रस्य नारायण ऋषिः अनुष्ठुप् छन्दः श्रीमहाकाली महालक्ष्मी महासरस्वत्यो देवताः श्रीदुर्गा प्रीत्यर्थं सप्तश्लोकी दुर्गा पाठे विनियोगः ॐ ज्ञानिनामपि चेतांसि देवी भगवती हि सा बलादाकृष्य मोहाय महामाया प्रयच्छति
दुर्गे स्मृता हरसि भीतिमशेषजन्तोः स्वस्थैः स्मृता मतिमतीव शुभान् ददासि दारिद्र्यदुःखभयहारिणि का त्वदन्या सर्वोपकारकरणाय सदार्द्रचित्ता सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरि नारायणि नमोऽस्तु ते शरणागतदीनार्तपरित्राणपरायणे सर्वस्यार्तिहरे देवि नारायणि नमोऽस्तु ते सर्वस्वरूपे सर्वेशे सर्वशक्तिसमन्विते भयेभ्यस्त्राहि नो देवि दुर्गे देवि नमोऽस्तु ते रोगानशेषानपहंसि तुष्टारुष्टातु कामान् सकलानभीष्टान् त्वामाश्रितानान्न विपन्नराणां त्वामाश्रिता ह्याश्रयतां प्रयान्ति सर्वबाधा प्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव त्वया कार्यमस्मद्वैरिविनाशनम् अथ सप्तश्लोकी दुर्गा शिव उवाच देवि त्वं भक्तसुलभे सर्वकार्यविधायिने कलौ हि कार्यसिद्ध्यर्थमुपायं ब्रूहि यत्नतः देव्युवाच शृणु देव प्रवक्ष्यामि कलौ सर्वेष्टसाधनम् मया तवैव स्नेहेनाप्यम्बास्तुतिः प्रकाश्यते ओम श्री दुर्गा सप्तश्लोकी स्तोत्रमन्त्रस्य नारायण ऋषिः अनुष्टुप् छन्दः श्री महाकाली महालक्ष्मी महासरस्वत्यो देवताः श्री दुर्गा प्रीत्यर्थं सप्तश्लोकी दुर्गा पाठे विनियोगः ओं नानि नामपि चेतांसि देवी भगवती हि सा बलादाकृष्य मोहाय महामाया प्रयच्छते दुर्गे स्मृता हरसि भीतिमशेषजन्तोः स्वस्थैः स्मृता मतिमतीव शुभान् ददासि दारिद्र्यदुःखभयहारिणि का त्वदन्या सर्वोपकारकरणाय सदार्द्रचित्ता सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरि नारायणि नमोऽस्तु ते शरणागत दीनार्त परित्राणपरायणे सर्वस्यार्तिहरे देवि नारायणि नमोऽस्तु ते सर्वस्वरूपे सर्वेशे सर्वशक्तिसमन्विते भयेभ्यस्त्राहि नो देवि दुर्गे देवि नमोऽस्तु ते रोगानशेषानपहंसि तुष्टारुष्टातु कामान् सकलानभीष्टान् त्वामाश्रितानान्न विपन्नराणां त्वामाश्रिता ह्याश्रयतां प्रयान्ते सर्वबाधा प्रशमनं त्रैलोक्यस्याखिलेश्वरे एवमेव त्वया कार्यमस्मद्वैरिविनाशनम्। ओम